जननी त्वं गायत्र्या सावित्र्या रूपं त्वं च सरस्वती रूपं धत्ते बहुरूपं जय देवी जय देवी वन्दे गायत्री सावित्री जय देवी जय देवी त्रिपदां त्रिदशैः सर्वैः नित्यार्पितचरणां नित्यार्पितचरणां विपुलाधीनां वन्दे पूजां जय देवी जय देवी वन्दे गायत्री पञ्चास्मान् संसारात् उत्तर सावित्री जय नीलश्वेतमुखा आपने चपला तो पहना है? विंशतिवर्णयुता जय देवी जय देवी वन्दे गायत्री वन्दे
गायत्री ध्वन्यास्मान् संसारात् ध्वन्यास्मान् संसारात् उत्तरसावित्री जय देवी स्तवनं ते प्रतिमन्त्रं विहितं वेदार्थे ध्यायति मनसा ध्यायति मनसा पूर्णं कुरुषे जय देवी वन्दे गायत्री वन्दे गायत्री द्वन्द्वात्मान् संसारात् द्वन्द्वात्मान् संसारात् उत्तर सावित्री जय देवी वरदा भयाङ्कुशानि दशाकपालगुणं जननी कमलयुगम् जय देवी वन्दे गायत्री वन्दे गायत्री द्वन्द्वात्मान् संसारात् द्वन्द्वात्मान् संसारात् उत्तरसावित्री जय देवी भगवती सौन्दर्यम् उपमासमतीतं त्वच्चरणाम्बुजयुग्मं नमामि बहुवारम् जय देवी वन्दे गायत्री वन्दे गायत्री द्वन्द्वात्मान् संसारात् द्वन्द्वात्मान् संसारात् उत्तरसावित्री जय देवी ज्योतिर्मयदीपैः आराधिक्यं कुर्वे शिरसत्वाचरणम् जय देवी वन्दे गायत्री वन्दे गायत्री द्वन्द्वात्मान् संसारात् द्वन्द्वात्मान् संसारात् उत्तरसावित्री जय देवी कर्पूरगौरं करुणावतारं संसारसारं हृदयेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवां भवानी सहितां नमामि कदलीगर्भसम्भूतं कर्पूरं सुप्रदीपिताम् आराधिक्यमां
मृत्तिकायै समाहनायै मण्डपस्थदेवता सहितायै भगवत्यै श्रीगायत्र्यै नमः। महानीराजनं दर्शयामि जलेन शीतलीकरणं पुष्पैः देव्याभिवन्दनम् हस्ताभ्याम् आत्मवन्दनम् हस्तप्रक्षालनम् गङ्गास्थिरं तोयं ग्रामितं देवतोपरि अङ्गरग्नं मनुष्याणां सर्वं पापं व्यपोहति सर्वं दष्टं व्यपोहति सर्वं दुःखं व्यपोहति सर्वं रोगं विनश्यति। आर्घ्यचक्रणं हस्तप्रक्षालनं मन्त्रपुष्पाञ्जलिः। हरिः ओं यत्नेन यज्ञमयजन्त देवा तानि धर्माणि प्रथमान्यासन्नो स्वस्ति